पर्पटान् कृतवती वा मातः? अहमिदानीमेव खादितुम् इच्छामि। भर्जयित्वा ददातु। एते पर्पटाः शुष्काः न अभवन् पुत्री, भर्जयितुं न शक्यते। श्वः प्रातःकाले एतान् पर्पटान् आतपे स्थापयिष्यामि। सायङ्कालपर्यन्तम् एते शुष्काः भविष्यन्ति। श्वः रात्रौ भोजनसमये तैलेन भर्जयित्वा दास्यामि। अस्तु, इदानीं किमपि खादितुमस्ति वा? इदानीं खादितुं कदलीफलमस्ति, आम्रफलमस्ति, सेवं फलमपि अस्ति। किम् इच्छसि? अहम् आम्रफलम् इच्छामि। अस्तु, आम्रफलं खादितुम् इच्छसि वा? पाकशालायाम् अस्ति, स्वीकुरु। सम्यक् प्रक्षाल्य खाद।